सः एषः इत्यनयोः विसर्गः लुप्यते। विसर्गः हलिपरे लुप्यते इति तस्य विशेष नियमः। तत्र एतत् तदोः सोर्लोपः इति सूत्रमस्ति। अनकोः इति एतत् तदोः सोर्लोपो अनको अनै समासे हलि அப்படின்னு सूत्रं பெரிய सूत्रम् अस्ति। एतत् तदोः सोर्लोपः अनकोनै समासे हलि इति। तस्य अर्थः कः इत्युक्ते एतत् तदोः नाम एषः सः इति अनयोः इति अर्थः। तत्र पुल्लिङ्गस्वरूपाणामेव अयं नियमः अस्ति। किमित्युक्ते एतत् इति तस्य विसर्गः एव नास्ति, तद् तस्यापि विसर्गः एव नास्ति। एषा सा तत्रापि विसर्गः नास्ति। एषः सः इत्यनयोः एव एतत् तदोः सोर्लोपः। सोर्लोपः नाम सुप्रत्ययस्य लोपः भवति इत्यर्थः। कदा हलि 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 इति सूत्रान्ते अस्ति। एतत् तदोः सोर्लोपः अनको अनको नै समासे हलि अनक अनय समासे। अनकः नाम कप्रत्ययान्तो नास्ति इत्यर्थः। स सः इत्यस्य सकः इत्यपि भवितुमर्हति। एषः इत्यस्य एषकः इत्यपि भवितुमर्हति। कप्रत्ययः कप्रत्ययस्य योजनं सर्वेषां सुबन्तानाम् अन्ते भवितुमर्हति विदौट् चेञ्जिङ्ग् द मीनिङ्ग्। रामः रामकः भवितुमर्हति, कृष्णः कृष्णकः भवितुमर्हति, बालः बालकः बालकः इति तत्र तु अल्पार्थे कप् इत्यनेन सूत्रेण कप् प्रत्ययः। अत्र तु कप्रत्ययः विकल्पेन सर्वत्र इति कश्चित् नियमः अस्ति। तादृशं सकः इत्यपि भवितुमर्हति, सकः एषकः इत्यपि भवितुमर्हति। यत्र सकः रुद्रः इत्यस्ति सको रुद्रः इति भवति। सः रुद्रः इत्यस्ति चेत् स रुद्रः इत्येव भवति। सकः रुद्रः इत्यस्ति चेत् सको रुद्रः इति भवति। सको रुद्रः विसर्गस्य लोपः न भवति, विसर्गः न भवति। तत्र ऋत्वमेव अस्ति, ऋत्वस्य उत्वं तदनन्तरं पूर्वेण अकारेण सह तस्य गुणसन्धिर्भवति, तेन सको इति भवति। सको एषको रुद्रः सको रुद्रः एषको रुद्रः इति मन्त्रः अस्ति। एषको रुद्रः इति अस्ति। एषकः रुद्रः तत्र विसर्गस्य लोपः न भवति। विसर्गस्य लोपः न भवति। अनकः इत्यस्य अर्थः अयमेव। अनकः अनै समासे न सः असः न एषः अनेषः। अनेषः रुद्रः अनेषो रुद्रः इत्येव भवेत्। असः रुद्रः असो रुद्रः इत्येव भवेत्। तत्र विसर्गस्य लोपः न भवति। तत्र अथो रो पृते इत्यनेन उत्वप्रसक्तिः ततः गुणसन्धिः इति तत्र स्थितिः। एवं सः एषः इति अत्र यत्र सकः एषकः इति न भवति, असः अनेकशः इति न भवति, तत्र तु हलिपरे विसर्गस्य लोपः भवत्येव इति। हलिपरे हलिपरे नाम सर्वेषु व्यञ्जनवर्णेषु परेषु इत्यर्थः। इदानीं प्रश्नः उत्पद्यते, सः आगच्छति इत्यत्र। सः आगच्छति अत्र कः नियमः? स आगच्छति इत्येव वदामः। सः आगच्छति यत्र स आगच्छति। अतो भो भगो अपूर्वस्य योषि इत्यनेन सूत्रेण तत्र ऋत्वस्य यत्वं तत्र विसर्गस्य प्रसक्तिरेव नास्ति। सर् इति स्थिते एषर् इति स्थिते ऋत्वस्य एषर् सुप्रत्ययः अस्ति किल, तत्र सु ससजुषरुः इत्यनेन सुप्रत्ययस्य ऋत्वं ऋत्वे प्राप्ते उकारस्य लोपः तस्य आनुनासिक्यात् इति कृत्वा सर् एषर् इति भवति। सर् एषर् इति यत्र भवति तत्र किं भवति? तत्र तस्य यत्वं भवति। भो भगो अभो अपूर्वस्य योषि इत्यनेन सूत्रेण यत्वं भवति। सै एषै अर्जुनै युधिष्ठिरै इति यकारः भवति। तदनन्तरं तु लोपसाकल्यस्य इत्यनेन यकारस्य लोपः। तत्र यकारस्य लोपः वर्तते, न विसर्गस्य लोपः। विसर्गस्य प्रसक्तिरेव नास्ति। विसर्ग उत्पादनात् पूर्वमेव तत्र यत्वस्य प्रसक्तिः।
यत्त्वस्य उदयः इति कृत्वा तत्र स आगच्छति, राम आगच्छति, भरतो गच्छति, भरत आगच्छति इति वदामः किल। अर्जुन उवाच तत्र यकारस्य लोपः लोपसाकल्यस्य अर्जुनै उवाच इत्यपि वक्तुं शक्यते, वैकल्पिकम्। अर्जुनै उवाच इत्यपि वक्तुं शक्यते, परन्तु कदापि यकारस्य लोपः एव सर्वत्र क्रियते, परन्तु वकारस्य लोपः न क्रियते। उभावपि एते अपि इति यत्र वदामः तत्र एत अपि इत्येव, एत अपि तत्र यकारस्य लोपः भवति, परन्तु उभौ अपि इति यत्र वदामः तत्र उभा अपि इति न वदामः, उभावपि इत्येव। वकारस्य लोपः न क्रियते, एतत् सूक्ष्मरीत्या। अस्तु, स्वधर्मः इत्येव अस्ति किल, विसर्गस्य लोपो नास्ति, विसर्गस्य प्रसक्तिरेव नास्ति। स्वधर्मै, स्वधर्मर् इत्येव, स्वधर्मै इत्येव यकारस्य लोपसाकल्यस्य ज्ञानेन लोपः। लोपो व्योर्वलि इत्यपि अस्ति, तेनापि लोपः भवितुमर्हति।